श्री षडानन स्तुतिः। श्रीगौरी सहिते सपालनयनादुद्भूतमज्ञासुगा व्यूढं विष्णुपदीपय शरवणे सम्भूतमन्यादृशम् षोडाविग्रहसुन्दरास्य ममलं श्रीकृत्तिकाप्रीतये सर्वाण्यं कविभूषणं स्फुरतु मच्चित्ते गुहाख्यं महा त्रिषडकृशतृगब्जः षण्मुखाम्भोरुहश्रीः द्विषडतुलभुजाढ्याः कोटिकन्दर्पशोभः सिकिवरमधिरूढः शिक्षयन् सर्वलोकान् कलयतु मम भव्यं कार्तिकेये महात्मा यद्रूपं निर्गुणं ते तदिह गुणमहायोगिभिर्ध्यानगम्यं यच्चान्यद्विश्वरूपं तदनवधितया योगिभिश्चाप्यचिन्त्यम् षड्वक्त्राष्टादशाक्षाद्युपहितकरुणामूर्तिरेषैव भाति स्वाराध्याशेषदुःखप्रशमनबहुलीलास्पदा चाप्यतुल्या यच्छ्रीमत्पादपङ्केरुहयुगलमहापादुके स्वस्वमूर्ध्ना धर्तुं विष्णुप्रमुख्या अपि च सुमनसः प्रागकुर्वंस्तपांसि तत्तादृक्स्थूलभूतं पदकमलयुगं योगिहृद्यानगम्यम् श्रीसुब्रह्मण्यसाक्षात् स्फुरतु मम हृदि त्वत्कटाक्षेण नित्यम् यस्य श्रीसमुकामराश्च जगति क्रीडां च बाल्योद्भवां चित्रारोपितमानुषा इव समालोक्या भवं स्तम्भिताः लोकोपद्रवकृत्सनारदपसूर्यस्या भवद्वाहनं सोऽस्मान् पातु निरन्तरं करुणया श्रीबालशान्मातुराः येन साक्षात् चतुर्वक्त्रः प्रणवार्धविनिर्णये कारागृहं प्रापितो भूसुब्रह्मण्यः स पातु मां कारुण्यद्रुतपञ्चकृत्य निरतस्यानन्दमूर्तेर्मुखैः श्रीशम्भो सह पञ्चभिश्च गिरिजावक्त्रं मिलित्वामलम् यस्य श्रीशिवशक्त्यभिन्नवपुषो वक्त्राब्जषट्काकृतिम् धत्ते सोऽसुरवंशभूधरपविः सेनापतिः पातु नः यः शक्त्या तारकोरः स्थलमतिकठिनं क्रौञ्चगोत्रं च भित्त्वा हत्वा तत्सैन्यशेषं निखिलमपि च तान् वीरबाहुप्रमुख्यान् उद्धृत्वा युद्धरङ्गे सपदि च कुसुमैर्वर्षितो नाकिबृन्दैः पायादायासतोऽस्मान् स झटिति करुणाराशिरीशानसूनुः यद्धूतो वीरबाहुः सपदि जलनिधिं व्योममार्गेण तीर्त्वा जित्वा लङ्कां समेत्य द्रुतमथनगरीं वीरमाहेन्द्रनाम्नीं देवानाश्वास्य शूरप्रहितमपि बलं तत्सभां गोपुरादीन् भित्त्वा यत्पादपद्मं पुनरपि च समेत्यानमत्तं भजेऽहम् यो वैकुण्ठादिदेवैस्तुतपदकमलो वीरभूतादिसैन्यैः संवीतो यो नभस्तो झटिति जलनिधिं योपधेनैव तीर्त्वा
सूरद्वीपोत्तरस्यां दिशि मणिविलसद्दे मकुटाख्यपूर्यां त्वष्टर्निर्माणजायां कृतवसतिरभूत्पातु नः षण्मुखः सः नानाभूतौघविध्वंसितनिजपृतनो निर्जिनतश्चद्विरावृत्या लब्धस्वावमाने निजपितरि ततः सङ्गरे भानुकोपः मायीयत्पादभृत्यप्रवरतरमहावीरबाहुप्रणष्टप्राणो भूत्सोऽस्तु नित्यम् विमलतरमहाश्रेयसे तारकारिः येन कृच्छ्रेण निहतः सिंहवक्त्रो महाबलः द्विसहस्रभुजो भीमः ससैन्यस्तं गुहं भजे भूरिभीषणमहायुधारवक्षोभिताप्तिगणयुद्धमण्डलः सिंहवक्त्रशिवपुत्रयोरिवा सूरापत्यगणेषु यस्य गणपैर्नष्टेषु सिंहाननो दैत्यः क्रूरबलो सुरेन्द्रसहजः सेनासहस्रैर्युतः युद्धे छिन्नभुजोत्तमाङ्गनिकरो यद्बाहुवज्राहतो मृत्युं प्राप समृत्युजन्यभयतो मां पातु वल्लीश्वरः अष्टोत्तरसहस्राण्डप्राप्तसूर्यबलं महत् क्षणेन यः संहृतवान् स गुहः पातु मां सदा अण्डभित्तिपरिकम्पिभीषणक्रूरसैन्यपरिवारपूर्णयोः सूरपद्मगुहयोर्महारणः सूरपद्मगुहयोरिवोल्फनः नानारूपधरश्च निस्तुलबलो नानाविधैरायुधैर्युद्धं दिक्षु विदिक्षु दर्शितमहाकायोण्डषण्डेष्वपि यः शक्यासु विभिन्नतामुपगतः सूरो भवद्वाहनं केतुश्चापि नमामि यस्य शिरसा तस्याङ्घ्रिपङ्केरुहे केकिकुक्कुटरूपाभ्यां यस्य वाहनकेतुताम् अद्यापि वहते सूरस्तं ध्यायाम्यन्वहं हृदि देवैः सम्पूजितो यो बहुविधसुमनो वर्षिभिर्भूरिहर्षैर्धृत्रारिं स्वर्गलोके विपुलतरमहावैभवैरभ्यषिञ्चत् तद्धत्तां तस्य कन्यां स्वयमपि कृपया देवयानामुदुह्या श्रीमत्कैलासमापधृतमधलवलिं चोद्वहंस्तं भजेऽहम् तत्रानन्तगुणाभिराममतुलं चाग्रेणमन्तं सुतम् यं दृष्ट्वा निखिल प्रपञ्चपितरा वाग्राय मूर्ध्यादरात् स्वात्मानन्दसुखातिसायि परमानन्दं समाजग्मतुः मच्चित्तभ्रमरो वसत्वनुदिनं तत्पादपद्मां तरे दुष्पुत्रैर्जननी सती पतिमती कोपोत्थतैस्वैरिणी रण्डासीत्यतिनिन्दितापि न तथा भूयाद्यदा तत्त्वतः दुष्पाषण्डिजनैर्दुराग्रहपरैस्कान्दं पुराणं महत् मध्येत्युक्तमपि क्वचिच्च न तथा भूयात् तदा सत्यतः किं तु तद्दूषणात् तेषामेव कुत्सितजन्मनाम् ऐहिकामुष्मिकमहापुरुषार्थक्षयो भवेत्
यत्संहिता षट्कमध्ये द्वितीया सूतसंहिता भाति वेदशिरो भूषा स्कान्दं तत्केन वर्ण्यते यस्य शम्भौ परा भक्तिर्यस्मिन्नीश कृपामला अपांसुला यस्य माता तस्य स्कान्दे भवेद्रतिः षडाननस्तुतिमिमां यो जपेदनुवासरम् धर्ममर्थं च कामं च मोक्षं चापि स विन्दति इति श्री षडाननस्तुतिः सम्पूर्णम्।